ॐ गुं गुरुभ्यो नमः। ॐ गं गणपतये नमः। ॐ सं सरस्वत्यै नमः। ओङ्कारപ്പൊरुळं जगज्जननि निन्पादं स्मरिचन्वहं शङ्काहीनमुरचिडां सविनयं सत्यं परं धीमहि। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। संसारसागरे मग्नं दीनं मम करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवर्णवाद्। श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डे 9ाधिकशततमः सर्गः। जाबालेस्तु वचः श्रुत्वा रामः सत्यवतं वरा उवाच परया सूक्त्या स्वबुद्ध्या च विपन्नया। भवान् मे प्रियकामार्थं वचनं यदि होक्तवान् अकार्यं कार्यसङ्काशमपथ्यं पथ्यसंमितं निर्मर्यादस्तु पुरुषः पापाचारसमन्विता। मानं न लभते सत्सु भिन्नचारित्रदर्शन कुलीनम् अकुलीनं वा वीरं पुरुषमानिनं चारित्रमेव व्याख्यादिशुचिं वा यदि वा शुचिम् अनार्यस्त्वर्यसङ्काशं शौचाद्हीनस्तथा शुचि लक्षण्यव अलक्षण्यो दुःशीलशीलवानिव अधर्मं धर्मवेषेण यदीमं लोकसङ्करम् अधिपत्स्ये शुभं हित्वा क्रियां विधिविवर्जितं कश्चिदयान पुरुषः कार्याकार्यविचक्षण बहुमंस्यदिमं लोके दुर्वृत्तं लोकदूषणं कस्य यस्यामहं वृत्तं केन वा स्वर्गमाप्नुयात् अनया वर्तमानोऽहं वृत्याहीनप्रतिज्ञया कामवृत्तस्त्वयं लोककृत्स्नः समुपवर्तते। यद्वृत्ता सन्ति राजानस्तद्वृत्ता सन्ति हि प्रजा सत्यमेवानृशंसं च राजवृत्तं सनातनं तस्मात् सत्यात्मकं राज्यं सत्ये लोकप्रतिष्ठिता। ऋषयश्चैव देवाश्च सत्यमेव हि मेनिरे सत्यवादे हि लोकेऽस्मिन् परमं गच्छति क्षयम् उद्विज्वन्ते यथा सर्पान् नरादनृतवादिना धर्मः सत्यं परो लोके मूलं सर्वस्य चोच्यते। सत्यमेवेश्चरो लोके सत्ये पथ्या प्रतिष्ठिता सत्यमूलानि सर्वाणि सत्यन्नास्ति परं पदं दत्तमिष्टं हुतं चैव तप्तानि च तपांसि च वेदाः सत्यप्रतिष्ठानास्तस्मात् सत्यपरो भवेत्। एकः पालयते लोकमेकः पालयते कुलं मज्जत्येको हि निरय एकः स्वर्गं महीयते। सोऽहं पितृर्नियोगं तु किमर्थं नानुपालये सत्यप्रतिश्रवः सत्यं सत्येन समयीकृतः नैव लोभं न मोहाद्यान् न ह्यज्ञानाप्तमोन्विता सेतुं सत्यस्य देस्त्यामि गुरो सत्यप्रतिज्ञवा असत्यसन्धस्य सतश्चल स्थिरचेतसा
नैव देवा न पितरः प्रतिच्छन्तीति न श्रुतं प्रत्यगात्मामिमं धर्मं सत्यं पश्याम्यहं ध्रुवं हारसत्पुरुषैश्चिर्नस्तदर्थमभिमन्यते क्षात्रं धर्ममहं त्यक्षे ह्यः धर्म अधर्मं धर्मसंहितं क्षुद्रैर्नृशंसैलुब्धैश्च सेवितं पापकर्मभिः कायेन कुरुते पापं मनसा सम्प्रधर्य च अनृतं जिह्वया चाहत् त्रिविधं कर्मपातकं भूमिकीर्तिर्यशो लक्ष्मीपुरुषं प्रार्थयन्ति हि सत्यं समनुवर्तन्ते सत्यमेव भजेत्तदा श्रेष्ठं ह्यनर्यमेवं स्याद्यद्भवानवधर्यमम् आह युक्तिकरैर्वाक्यैरिदं भद्रं कुरुष्वः कथं ह्याहं प्रतिज्ञाय वनवासमिमं गुरौ भरतस्य करिष्यामि वचो हित्वा गुरोर्वचः स्थिरा मया प्रतिज्ञाता प्रतिज्ञा गुरुसन्निधौ प्रहृष्यमाणा सा देवी च भक्तदा वनवासं वसन्नेवं शुचिर्नियतभोजन मूलैः पुष्पैः फलैः पुण्यैः पितृर्देवांश्च तर्पयन् सन्तुष्टपञ्चवर्गोऽहं लोकयात्रां प्रवर्तये अकुहश्रद्धानः सन् कार्याकार्यविचक्षण कर्मभूमिमिमं प्राप्य कर्तव्यं कर्म यच्छुभम् अग्निर्वायुश्च सोमश्च कर्मणां फलभागिना शतं क्रतो नामाह्यत्य देवरात्रिदिवं गता तपंस्युग्राणि च स्थाय दिवं यादा महर्षया अमृष्यमाणः पुनरुग्रतेजा निशम्य तन्नास्तिकहेतुवाक्यम् अथ ब्रवीतं नृपतेस्तनूजो विगर्हमाणो वचनानि तस्य सत्यं च धर्मं च पराक्रमं च भूतानुकम्पं प्रियवादितं च द्विजोदिदेवादिथिपूजनं च पन्थानमाहुस्त्रिदिवस्य सन्तः तेनैव ज्ञाय यदावदर्थमेकोदयं सम्प्रतिपद्य विप्रा धर्मच्चरं तः सकलं यथावत् कंक्षन्ति लोकागममप्रमत्ता निन्दाम्यहं कर्मविदुः कृतं तत् यस्त्वामगृह्णाद्विषमस्तबुद्धिं बुद्ध्या नयैवं विधयाचरन्तं सुनास्तिकं धर्मपथादपेदम् यथा हि चोरः स तथा हि बुद्धस्तथागतं नास्तिकमत्र विद्धि तस्मद्धियः शङ्क्यतमप्रजानं न नास्तिकेनाभिमुखो बुधः स्यात् त्यक्तो जना पूर्वतरे वरश्च शुभानि कर्माणि बहूनि चक्रु जित्वा सदेमं च परं च लोकं तस्मद्विजा स्वास्तिहुतं कृतं च धर्मे रताः सत्पुरुषैः समेतास्तेजस्विनो दानगुणप्रधाना अहिंसका वीतमलश्च लोके भवन्ति पूज्या मुनयः प्रधाना इति ब्रुवन्तं वचनं सरोषं रामं महात्मानमदीनसत्त्व उवाच तथ्यं पुनरास्तिकं च सत्यं वचः सानुनयं च विप्र न नास्तिकानां वचनं ब्रवीम्यहं न नास्तिकोऽहं न च नास्ति किञ्चन समीक्ष्य कालं पुनरास्तिको भवं भवेयकाले पुनरेव नास्तिकः स चापि कालोऽयमुपागतः शनैः यथा मया नास्तिकवा गुरुदीरिता
निवर्तनार्थं तव रामकारणात् प्रसादनार्थं च मयैतदीरितम्। इत्यार्थे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसाहस्रिकायां संहितायाम् अयोध्याकाण्डे सत्यप्रशंसा नाम नवाधिकशततमः सर्गः। രാമ രാമ